ॐ श्रीपरमात्मने नमः श्रीमद्भगवद्गीता अतद्वादशोऽध्यायः अर्जुन उवाच एवं सततयुक्ता ये भक्तास्त्वां पर्युपासते ये चाप्यक्षरमव्यक्तन् तेषां के योगवित्तमाः श्रीभगवानुवाचा मय्यावेश्य मनोये मान् नित्ययुक्ता उपासते श्रद्धया परयोपेतास्ते मे युक्ततमामताः ये त्वक्षरमनिर्देश्यम् अव्यक्तं पर्युपासते सर्वत्र गमचिन्त्यं कूटस्थमचलन्ध्रुवम् सन्नियम्येन्द्रियग्रामम् सर्वत्र समबुद्धयः ते प्राप्नुवन्ति मामेव सर्वभूतहिते रथाः क्लेशोऽधिगतरस्तेषाम् अव्यक्तासक्तचेतसाम् अव्यक्ता हि गतिर्दुःखन् देहवद्भिरवाप्यते ये तु सर्वाणि कर्माणि मयि सन्न्यस्य मत्पराः अनन्येनैव योगेन मान्ध्यायन्त उपासते तेषामहंसमुद्धर्ता मृत्युसंसारसागरात् भवामि न चिरात्पार्था मय्यावेशितचेतसां मय्येव मनादत्स्व मयि निवेशय निवसिष्यसि मय्येव अथ संशयः अथ चित्तं समाधातु न शक्नोषि मयि स्थिरम् अभ्यास योगे न तथो मामिच्छाप्तुन्दनंजय अभ्यासेऽप्यसमर्थोऽसि मत्कर्म परमो भव मदर्थमपि कर्माणि कुर्वन् सिद्धिमवाप्स्यसि अतैतदप्यशक्तोऽसि कर्तुम् अद्योगमाश्रितः सर्वकर्मफलत्यागन् तथ कुरु यथात्मवान् श्रेयो हि ज्ञानमभ्यासाच् ज्ञानाध्यानो विशिष्यते ध्यानात्कर्मफलत्यागस्त्यागाच्छान्तिरनन्तरम् अद्वेष्टा सर्वभूतानाम् मैत्रः करुण एव च निर्ममो निरहङ्कारस् समदुःखः सुखक्षमी सन्तुष्टः सततै योगी यतात्मा दृढनिश्चयः मय्यर्पितमनो बुद्धिर्यो मद्भक्तः स मे प्रियः यस्मान्नो द्विजते लोको लोकान्नो द्विजते च यः हर्षामर्षभयोद्वेगैर्मुक्तो यः स च मे प्रियः अनपेक्षश्रुचिर्दक्ष उदासीनो गतौ व्यतः सर्वारम्भपरित्यागी यो मद्भक्तः स मे प्रियः यो न हृष्यति न द्वेष्टि न शोचति न काङ्क्षति शुभाशुभपरित्यागी भक्तिमान्यः स प्रियः समशत्रौ च मित्रे च तथामानापमानयोः शीतोष्णसुखदुःखेषु समःसङ्गविवर्जितः तुल्यनिन्दास्तु तिर्मौनी सन्तुष्टो येन केनचित् मे प्रियो नरः ये तु धर्म्यामृतमिदयी यथोक्तम् पर्युपासते श्रद्धदानामत्परमा भक्तास्तेऽतीव मे प्रियाः ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायाय योगशास्त्रे श्रीकृष्णार्जुनसंवादे भक्तियोगो नाम द्वादशोऽध्यायः ॐ श्रीकृष्णार्पणमस्तु